धर्म समर्पयामि हिरण्यवर्णां हरिणीं सवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेद ममावह गोदेव्यैः नमो नमः आवाहयामि तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहं गोदेव्यैः नमो नमः नवरत्नविजयं सिंहासनार्थे अक्षरान् समर्पयामि अश्वपूर्वां प्रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमभक्वजे श्रीर्मा देवी तुषदां गोदेव्यैः नमो नमः पादयोः पाद्यं समर्पयामि कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तां महोभक्वजे श्रियं गोदेव्यैः नमो नमः हस्तयोर्घ्यं समर्पयामि चन्द्रां प्रभासां निशसाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे रक्षितां तां वृणे गोदेव्यैः नमो नमः मुखे आचमनीयं समर्पयामि आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नदन्तमाजान्तराजाश्च बाह्या लक्ष्मीः गोदेव्यैः नमो नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि उपैतमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्ट्रेऽस्मिन् कीर्तिमृद्धं ददातु मे गोदेव्यैः नमो नमः वस्त्रार्थे पुष्पं समर्पयामि क्षित्पिपाशाबलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्गतमेग्रहान् गोदेव्यैः नमो नमः उपवीतार्थे पुष्पं समर्पयामि गन्धद्वारां दराधरिषां नित्यपुष्टाङ्गरीशिनीम् ईश्वरीं सर्वभूतानां तामिहोपक्वजे श्रीजं गोदेव्यैः नमो नमः श्रीगन्धान् धारयामि मनसः काममाकोतिं वाचः सत्यवशीमहे पशूनां रूपमन्नस्महि श्रीश्रगदाजशः गोदेव्यैः नमो नमः आभरणार्थे अक्षरान् समर्पयामि अक्षरैः पूजयामि केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः प्रजे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः श्रीगोदेव्यै नमो नमः नानाविधपरफलपत्रपुष्पाक्षरान् समर्पयामि धूपं कर्दमेन प्रजाभूतामकशम्भवकर्दम श्रियं वासरे मे कुले मातरं पद्ममालिनीं गोदेव्यै नमो नमः धूपमाघ्रापयामि।